नारायणाय परिपूर्णगुणार्णवाय विश्वोदयस्थितिलयो नियतिप्रदाय ज्ञानप्रदाय विबुधासुरसौख्यदुःखसत्कारणाय वितताय नमो नमस्ते। अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहम्। मम नाम रविः। अहं बेङ्गळूरुनगरे वसामि। अपेक्सान् साफ्ट्वेर् संस्थायां कार्यं करोमि। आदौ मम गुरुं प्याटी आचार्यचरणान् वन्दित्वा वेदिकासीनम् अध्यक्षमहोदयान् नमस्कृत्य सभायां स्थितान् सर्वान् सस्नेहम् अभिनन्द्य वाल्मीकिरामायणस्य प्रथमाध्यायस्य सप्तपञ्चाशत्तमयोः श्लोकयोः अनुवादं करोमि। श्लोकः। स चास्य कथया वासा शबरीं धर्मचारिणीं श्रमणां धर्मनिपुणाम् अभिगच्छेति राघव। सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यग् रामो दशरथात्मजः। इदानीं पदच्छेदः। सः च अस्य कथयामास शबरीं धर्मचारिणीं श्रमणां धर्मनिपुणाम् अभिगच्छ इति राघव। सः अभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् रामः दशरथात्मजः। इदानीं शब्दस्वरूपं वदामि। सः सः तत्शब्दस्य दकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। सः च मध्ये विसर्ग अपवादनियमेन विसर्गलोपः भवति। च इति अव्ययं। च अस्य मध्ये सवर्णदीर्घसन्धिः भवति। अस्य इदं शब्दस्य मकारान्त पुल्लिङ्ग षष्ठीविभक्ति एकवचनं। कथयामास कथ वाक्यप्रबन्धने इति धातोः लिट्लकारः प्रथमपुरुष एकवचनं। कथयामास कथयामासतुः कथयामासुः। शबरी शब्दस्य दीर्घ इकारान्त स्त्रीलिङ्ग द्वितीया विभक्ति एकवचनं। धर्मचारिणी शब्दस्य दीर्घ इकारान्त स्त्रीलिङ्ग द्वितीया विभक्ति एकवचनं। धर्मे चरति इति धर्मचारिणी तां धर्मचारिणी। श्रमणा शब्दस्य दीर्घ आकारान्त स्त्रीलिङ्ग द्वितीया विभक्ति एकवचनं। धर्मे निपुणा धर्मनिपुणा तां धर्मनिपुणा। अभिगच्छ अभि इत्युपसर्गपूर्वकात् कमलृगतौ इति धातोः लोट्लकारः मध्यमपुरुष एकवचनं। अभिगच्छ इति मध्ये गुणसन्धिः भवति। इति अव्ययं। राघव शब्दस्य अकारान्त पुल्लिङ्ग सम्बोधना विभक्ति एकवचनं। सः तत्शब्दस्य दकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। सः अभ्यगच्छत् मध्ये विसर्गविशेषनियमेन ओकार अळ्सन्धिः भवति। अभ्यगच्छत् अभि इत्युपसर्गपूर्वकात् गमलृगतौ इति धातोः लङ्लकारः प्रथमपुरुष एकवचनं। अभ्यगच्छत् अत्र अन्तरतः यण्सन्धिः भवति। अभ्यगच्छत् महातेजः मध्ये अनुनासिकसन्धिः भवति। महातेज शब्दस्य सकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। महत्तेजः यस्य सः महातेजः इति विग्रहः। शबरी शब्दस्य दीर्घ इकारान्त स्त्रीलिङ्ग द्वितीया विभक्ति एकवचनं। शत्रुसूदन शब्दस्य अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। शबरी शब्दस्य दीर्घ इकारान्त स्त्रीलिङ्ग तृतीया विभक्ति एकवचनं। पूजिता शब्दस्य अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। सम्यक् इति अव्ययं। सम्यक् रामः मध्ये जष्टसन्धिः भवति। रामः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। राम दशरथात्मज शब्दस्य अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। आत्मा जायते इति आत्मजः दशरथस्य आत्मजः दशरथात्मजः। इदानीं भावार्थं वदामि। पूर्वस्मिन् श्लोके रामेण हतः कबन्धो नाम राक्षसः शापात् मुक्तः सन् स्वर्गं गच्छन् रामं प्रति इदं वचनम् अवदत्। हे राम, अस्मिन् वने शबरी नाम तपस्विनी वसति। सा न केवलं धर्मं जानाति अपितु धर्मम् आचरति च।
सा तव आगमनम् उत्कण्ठया प्रतीक्षते, तामेव गच्छ। ततः शत्रुनाशकः रामः तत्र गत्वा तेजस्वी दाशरथी शबर्या भक्त्या सत्कृतः इति द्वयोः श्लोकयोः भावार्थः। अनेन मम अल्पप्रयत्नेन कृतः अनुवादः समर्पितः। यद्यत्र किञ्चित् दोषं भवेत् तत् विदुषां क्षन्तव्यम्। मम गुरवे प्याटी आचार्य मार्गदर्शनार्थं हार्दिकं कृतज्ञता निवेदयामि। भवद्भ्यः सर्वेभ्यः सादरं धन्यवादः।